श्रीविघ्नेश्वरध्यानम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वाकीशात्याः सुमनसः सर्वातानामुपक्रमे यं नत्वा कृतकृत्याः शिष्टं नमामि गजाननं। श्री सरस्वती प्रार्थना। दोभिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां ददानां हस्तेनैकेन पद्मं चितमपि च शुकं पुस्तकं चापरेण। पासाङ्गुन्देन्दुशङ्ख स्फटिकमणिनिभा पासा मानसा पासमानसमाना सा मे वाग्देवदेयं निवसतु वदने सर्वदा सुप्रसन्ना। श्री वाल्मीकि स्तुतिः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानाथं को नयाति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। ஆஞ்சநேயர் தியானம். அஞ்சனானந்தனம் வீரம் ஜானகி சோகநாதனம் கபீசமஸ்தகந்தாரம் வந்தே லங்கா பயங்கரம். ஆஞ்சநேயமதி பாடலானனம் காஞ்சனாத்ரி கமனீய விக்கிரகம் பாரிஜாத தருமூலவாசினம் பாவயாமி பவமானநந்தனம். யத்ர யத்ர ரகுநாத கீர்த்தனம் தத்ர தத்ர கிருதமஸ்தகாஞ்சலிம் பாஷ்பவாரி பரிபூர்ணலோச்சனம் மாருதிம் நமத ராட்சசாந்தகம். மனோஜவம் மாருத துல்லிய வேகம் ஜிதேந்திரியம் புத்திமதாம் வரிஷ்டம் வாதாத்மஜம் வானரயுக்தம் ராம தியானம். ஏதவேத்யே பரே பும்சே चाते दशरथात्मजे वेद प्राचेतस दासे साक्षात् रामायणात्मना। वैदेहि सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुस्तकं वीरासने सुस्थितम् अग्रे वाचयति प्रवञ्चनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। अथ श्रीसङ्क्षेपरामायणम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारणं नारदं परिव्रज वाल्मीकिर्मुनिपुङ्गवम्। को नवस्मिन् साम्प्रतल्लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढो धृतः चारित्रेण च को युक्तः सर्वभूतेषु कोऽर्थः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः भवान् को जितक्रोधः युक्तिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। एतदिच्छाम्यहं श्रोतुं कौतूहलं मे महर्षे त्वं समर्थोऽसि अतुमेवं विधं नरं श्रुत्वा चैतत्त्रिलोकज्ञो प्रहृष्टो वाक्यमब्रवीत्। वो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्यामि इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विमलांसो महाबाहुः कम्बुग्रीवो महाहनुः। महारस्को महेश्वासो कोडजद्रुरिं तमः आजानुबाहुसुशिरा सुललाट सुविक्रमः समसमपिप्ताङ्ग भक्ताङ्ग सनिग्धवर्ण प्रधा भवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् चु शुभलक्षणः धर्मज्ञ सत्य छन्दस्य प्रजानां सहितेरदः यशस्वी ज्ञान सम्पन्न सुशीलस्य समाधिमान् प्रजापति समस्तीमान् दादारि मुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य स्वस्य धर्मस्य धनस्य वेद वेदाङ्ग तत्त्वज्ञो धनुर्वेदे सनिष्ठितः सर्वशास्त्रार्थतत्त्वज्ञ स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः रदिनात्मा विचक्षणः सर्वदा विक्तसत्त्विः समुद्र इव सिन्धुभिः आर्य सर्वसमच्चैव सदैव प्रियदर्शनः स चक्षर्वृणो वेद कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमपद प्रियदर्शनः। ओके। विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः कालाग्नि सदृश क्रोधे क्षमया पृथिवी समः धनतेन समत्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतिहां हितैर्युक्तं प्रकृतिप्रियकाम्यया यज्ञराज्येन संयोक्तुम् ऐचत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्यात्त कैकेयी पूर्वं दत्तवरा देवी वरमेन मया च ते विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनात् राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथप्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचन निर्देशात् कैकेय्या प्रियकारणा तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनु जगामः स्नेहात् विनय सम्पन्नः सुमित्रानन्दवर्धनः। भ्रातरं दयितो भ्रातुः सौरभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताभ्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया देवनेनेन वनं गत्वा नदीस्तीर्त्वा बहुदखाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसदन् कृत्वा रममाणावनेत्रयः देवगन्धर्वसङ्गाशाः तत्र तेन्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकादुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छत्राज्यं महाबलः स च कामवनं वीरो रामपादप्रसादकः। रत्वा तु समहात्मानं रामं सत्यपराक्रमम् अयाचत् प्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचोऽब्रवीत्। रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः। पादुके चास्य राज्याय न्यासं तत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः। सकामवनवाप्यैव रामपादाम्बुस्पृशन् नन्दिग्रामे करोत् राज्यं रामागमनकाङ्क्षया। तदेतु भरते श्रीमान् सत्यसन्तो जितेन्द्रियः। रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमन मनमेकाग्रो तण्डकान् प्रविवेशः। प्रविश्यतो महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं तदर्शः। सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तदा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम्। गट्कं च परमप्रीतस्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह। ऋषयोऽभ्यागमन् सर्वे वदायासुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां तदा वने। प्रतिज्ञातस्य रामेण वधस्संयति रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां। तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी। ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् करं त्रिशिरसैव दूषणं चैव राक्षसम्। निजगानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः। सहायं वरयामास मारीचं नाम राक्षसं पार्यमाणः बहुशो मारीचेन स रावणः। न विरोधो बलवता क्षमो रावण तेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः। जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् पवाह्य नृपात्मजौ। जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा सुतां श्रुत्वा च मैथिलीं। राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम्। गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनम्। निहतं निहत्य महाबाहुः ददाह स्वर्गतश्च सः न च स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवं सोऽभ्यगच्छन्महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् ग्रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनान् चैव। सुग्रीवेण समागतः। सुग्रीवायु च तत्सर्वं शंसद्रामो महाबलः। अदितस्य यथावृत्तं सीतया विशेषतः। सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः। चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षितं। ततो वानरराजेन वैरानुकथनं प्रति रामाय वेदितं सर्वं प्रणयात् तेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति। वालिनश्च बलं तत्र कथयामास वानरः। सुग्रीवश्चकितश्चासीत् नित्यं वीर्येण राघवे। राघवप्रत्ययार्थं तु दुन्दुभेः कायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम्। उत्स्मयित्वा महाबाहुः प्रेक्ष्य शास्ति महाबलः। पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं। बिभेद च पुनस्तालान् सप्तैकेन महेशुना। गिरिं रसातलं चैवं जनयन् प्रत्ययं तदा। ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः। किष्किन्धां रामसहितो जगाम च गुहां तदा। ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गळः। तेन नादेन महता निर्जगाम हरीश्वरः। अनुमान्य तदा तारां सुग्रीवेण समागतः। निजघान च तत्रैनं शरेणैकेन राघवः। सुग्रीववचनात् हत्वा वालिनमाहवे। सुग्रीवमेव तत्राज्ये राघवः प्रत्यपादयत्। स च सर्वान् समानीय वानरान् वानरर्षभः। दिशः प्रस्थापयामास तितृक्षुर्जनकात्मजां। ततो कृत्वस्य वचनात् सम्पातेर्हनुमान् बली। शतयोजनविस्तीर्णं उप्लुवे लवणार्णवम्। तत्र सङ्गां समासाद्य पुरीं रावणपालितां। तदर्श सीतां ध्यायन्ती अशोकवनिकां गतां। निवेशयित्वा वाभिज्ञानं प्रवृत्तिं च निवर्त्य च। समाश्वाच्य स वैदेही मर्दयामास तोरणं। पञ्चसेनाग्रकान् हत्वा सप्तमन्त्रिसुधानपि। शूरमशं च निष्पिष्य ग्रहणं समुपागमत्। तेनोत्तमात्मानं ज्ञात्वा पैतामहात्वरात्। मर्षयन् राक्षसान् वीरः यन्त्रिणस्तान् यदृच्छया। ततो दत्त्वा पुरीं लङ्कां ऋते सीतां च मैथिलीं। रामाय प्रियमात्माधुं पुनरायान् महाकपिः। सोऽपि गम्य महात्मानं कृत्वा रामं भरदक्षिणं। न्यवेद्यत मेयात्मा दृष्ट्वा सीतेति तत्त्वतः। ततः सुग्रीवसहितः गत्वा तीरं महोदते। समुद्रं शोभयामास सुरैरादित्यसन्निभैः। दर्शयामास सात्मानं समुद्रसरितां पतिः। समुद्रवचनाच्चैव नलं सेतुमकारयत्। तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे। रामः सीतामनुप्राप्य भरां व्रीडामुभागमत्। तमुवाच ततो रामः पुरुषं जनसंयति। अमृषयः मानसा सीता विवेश जलनं सधी। ततो निवचनात् सीतां ज्ञात्वा विगतकल्मषां। कर्मणा तेन महता त्रैलोकं सचराचरम्। कर्मणा तेन महता। कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः। अभिषिच्य जलङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरप्रमुमोदः। देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुकृत्वृतः। भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः। भरतस्यान्तिकं रामो हनुमन्तं विसर्जयत्। पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा। नन्दिग्रामे जडाहित्वा भ्रातृभिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान्। प्रहृष्टमुदितो लोकः तुष्टः पुष्टः सुधार्मिकः। निरामयो ह्यरोगश्च दुर्भिक्ष भयवर्जितः। न पुत्रमरणं किञ्चित् रक्षन्ति पुरुषाः क्वचित्। नार्यश्चावितवा नित्यं भविष्यन्ति पतिव्रताः। न निजं वयं किञ्चित् नाप्सुगपञ्चन्ति कञ्जन्तवः। न वा रजं वयं किञ्चित् नाभिज्वरकृतं तथा। न चाभिषुभयं तत्र न तत्परभयं तथा। न कराणि च राष्ट्राणि धनधान्ययुधानि च। नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा। अश्वमेतत्सतैर्दृष्ट्वा तथा बहुस्वर्णकैः। त्वां कोट्ययुधं तत्र ब्रह्मलोकं क्रयास्पतिः। असङ्ख्येयं धनं तत्र ब्राह्मणोऽप्यमहायशाः। राजवंशाञ्चल राजवंशाञ्चनसगुणान् स्थापयिष्यति यादवः। साधुर्वण्यं च लोकेऽस्मिन् स्वे स्वे धर्मनियोष्यति। दशवर्षसहस्राणि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति। इदं पवित्रं वारत्नं पुण्यं वेदस्य संहितं। यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते। एतदायुष्यं पदत् रामायणं नरः समुद्रपौत्रः सगणः वेद्यः महीयते। पदन्भुजो वा कृषवत्मनीयात् स्यात् क्षत्रियो गुरुमिवजित्वमीयात्। वणिज्ञजनः पण्यबलत्वमीयात् जनस्य शूद्रोऽपि महत्त्वमीयात्। श्री संक्षेपरामायणं सम्पूर्णम्। अथ एकश्लोकी सुन्दरकाण्डं यस्य श्री हनुमान् अनुग्रहबलात् तीर्णामुदिलीलयाः लङ्कां प्राप्य निशाम्य राम दयितां पङ्क्त्वा वनं राक्षसान् अक्षरत्तीन् विनिख्यत्य वीक्ष्य दशकं तक्त्वा पुरीं तां पुनः दीर्णाब्धिकबिर्युतः यमनमन्तं रामचन्द्रं भजे। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। पूजन्तं राम रामेति मधुरं मधुराक्षसं आरुग्य कविताशाखं वन्दे वाल्मीकि कोकिलं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतीं नमद राक्षसान्तकम्। नमोऽस्तु रामाय सलक्ष्मणाय देवै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रागमरुद्गणेभ्यः। मङ्गलं श्लोकम्। मङ्गलं कौशलेन्द्राय महनीय गुणाब्धये चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानं परिभागया भव्यरूपाय मङ्गलं सौमित्रिणा च जनाज्ञा सापपाणाद च सापपाणासितारिणे संसेव्यास सदा भाग्या स्वामिने मम मङ्गलम्। आजाद्यनगरीं दिव्याम् अभिक्षिप्ताय सीतया राधाधिराजरागाय रामभद्राय मङ्गलम्। मङ्गलाशासनपरैर्मदाचार्य परोगमैः सर्वैष्वपूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। ಸರಿ. चन्दिराय जनक राजराजमनोहराय मामकाभीष्टदाय महितमङ्गलम्। कुशलेशाय मन्द हासदाशभूषणाय वासवादिविनुतसत्वरदमङ्गलम्। चारुमेकरूपाय चन्दनादिसच्चिताय चारकटकशोभिताय पूरिमङ्गलम्। ललितरत्नमण्डलाय तुलसीवनमालिकाय ललतशतुषदेवाय चारुमङ्गलम्। देवकी पुत्रिराय देवदेवोत्तमाय शापजाति गुरुवाय भव्यमङ्गलम्। पुण्डरीकाक्षयाग पूर्णचन्द्रवदनाय अण्डचावाहनाय अतुलमङ्गलम्। विमलरूपाय ललित वेदान्तवेद्याय तमुखचित्तकामिदाय शुभकमङ्गलम्। कामदाय मृदुलहृदय कमलनिलासाय स्वामिपुत्रगिरिवराय सर्वमङ्गलम्। स्वामिपुत्रगिरिवराय सर्वमङ्गलम्। स्वामिपत्रगिरिवराय सर्वमङ्गलम्। ಸೂಪರ್. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः।